वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरादिमृत्युनाशकं गिरागुरुं श्रियाहरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयःपयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासनं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायकं स्वरादिलोकदायकं जरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजैर्धरन् श्रीणीन् विकारशून्यमानसैर्हृदा सदा विभावितं मुदा नमामि विघ्नपम् श्रमापनोदनक्षमं समाहितान्तरात्मना समाधिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं शमादिषड्गुणप्रदं नमामि तं विभूतये गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवा जनाश्चिरायुषोऽधिकश्रियः सुसूनवो न संशयः चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्दूराननम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभितान्द्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयं प्रधारिणं सरत्नहेमनूपुरं प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डितं प्रचण्डचारुचामरं गृहप्रदेन्दुसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चिविष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनै महामखेष्टकर्मसुश्रुतं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं
ललाटपट्टलुण्ठितामलेन्दुरोचिरुद्भटे वृतातिवर्चरस्वरोत्सरत्किरीट तेजसि फटाफटत् फटत् स्फुरत् फणाभयेन भोगिनां शिवाङ्कतः शिवाङ्कमाश्रयच्छिशौरतिर्मम अदभ्रविभ्रमभ्रमद्भुजाभुजङ्गभूत्कृतिर्निजाङ्कमानिनीशतो निशम्य नन्दिनः पितुः त्रसत्सु सङ्कुचन्तमम्बिकाकुचान्तरं यथा विशन्तमद्य बालचन्द्रबालबालकं भजे विनादिनन्दिने सविभ्रमं पराभ्रमन्मुख स्वमातृवेणीमागतां स्तनं निरीक्ष्य सम्भ्रमात् भुजङ्गशङ्कया परेत्य पित्र्यमङ्कमागतं ततो विशेषभूत्कृतैः कुतातिचित्कृतं नुमः विजृम्भमाण नन्दी घोर घोर घुर्घुरध्वनि प्रहासभासिताशमम्बिका समृद्धिवर्धिनम् उदित्वर प्रसृत्वरक्षरत्तर प्रभाभर प्रभात भानुभास्वरं भवस्व सम्भवं भजे अलङ्गृहीत चामरामरीजनातिवीजन प्रवातलोलितालकं नवेन्दुभालबालकं विलोलदुल्ललल्ललामशुण्डदण्डमण्डितं सतुण्डमुण्डमालिवक्रतुण्डमीड्यमाश्रये प्रफुल्लमौलिमाल्यमल्लिकामरन्दलेलिहा मिलन्निलिन्दमण्डलीच्छलेनयं स्तवीत्यलं त्रयी समस्तवर्णमालिका शरीरिणीवतं सुतं महेशितुर्मतङ्गजाननं भजाम्यहम् प्रचण्ड विघ्नखण्डनैः प्रबोधने सदोद्धुरः समर्थि सिद्धि साधना विधानबन्धुरः सबन्धुरस्तु मे विभूतये विभूति पाण्डुरः पुरःसरः सुरावलेर्मुखानुकारि सिन्धुरः अरालशैलबालिकालकान्तकान्तचन्द्रमोजकान्तिसौधमाधयन् मनोनुराधयन् गुरो सुसाध्य साधवं धियां धनानि साधयन्नयन्न शेषलेखनायको विनायको मुदेस्तु नः रसाङ्गयुग्नवेन्दुवत्सरे शुभे गणेशितु स्थितौ गणेश पञ्चचामरं व्यधातु मापति पतिः कविव्रजस्य यः पठेत् प्रतिप्रभातकं स पूर्णकामनो भवेति भानन प्रसादभाक् छात्रत्वे वसताकाशाम् विहितेयं यतस्तुतिः ततश्छात्रैरधीतेयं वैदुष्यं वर्धयेत् धिया मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते नताशुभाशुनाशकं नमामि तं विनायकम् न ते करातिभीकरं न बोधितार्कभास्वरं नमस्सुरारिनिर्जरं न ताधिकापदुत्तरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्
लोकशङ्करम् निरस्तदैत्यकुञ्जरम् दरेतरोदरम् वरम् वरेवक्त्रमक्षरम् कृपाकरम् क्षमाकरम् मुदाकरम् यशस्करम् नमस्करम् नमस्कृतम् नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनम् चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनम् सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणम् धनञ्जयादिभूषणम् कपोलदानवारणम् भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् निरन्तरे निरन्तरम् वसन्तमेव योगिनाम् तमेकदन्तमेव तम् विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्महम् प्रगायति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषताम् सुसाहिति सुपुत्रताम् समाहितायुरष्टभूतिमप्युपैति सोचिरा।